अथ श्रीसरस्वतीस्तोत्रं रविरुद्रपितामहविष्णुनुतं हरिचन्दनकुङ्कुमपङ्कयुतं मुनिवृन्दगणेन्द्रसमानयुतं तव नौमि सरस्वतिपादयुगं शशिशुद्ध सुधाहि मदामयुतं शरदम्बरबिम्बसमानकरम् बहुरत्नमनोहरकान्तियुतं तव नौमि सरस्वति पादयुगं भवभावविभाषितभिन्नपदं प्रभुचित्तसमाहितसिन्धुपदं तव नौमि सरस्वति भवसागरमज्जनभीतिनुतम् प्रतिपादितसन्ततिकारमिदं विमलाधिकशुद्धविशुद्धपदं तव नौमि सरस्वतिपादयुगं मतिहीनतनाशयपादमिदं सकलागमभाषितभिन्नपदं प्रभुचित्तसमाहितसिन्धुपदं तव नौमि सरस्वतिपादयुगं परिपूर्णमनोरथधामनिधिं परमार्थविचार्यविवेकविधिं सुरयोषित सर्वविभिन्नपदं तव नौमि सरस्वतिपादयुगं सुरमौलिमणिद्युतिशुभ्रकरं विषयोपमहाभयवर्णरम् निजकान्तिविलेपितचन्द्रशिवन् तव नौमि सरस्वतिपादयुगं गुणनैकपदस्थितिभीतिपदं गुणगौरवगर्वितसत्यपदं कमलोदर कोमलचारुतलं तव नौमि सरस्वतिपादयुगम् इदं स्तवं महापुण्यम् ब्रह्मणा च प्रकीर्तितं यः पठेत् प्रातरुत्थाय तस्य कण्ठे सरस्वती